శ్రీ గురుభ్యో నమః. హరే కృష్ణ అండి. ఎటువంటి కష్టాలనైనా తొలగించగలిగే మహామహిమాన్వితమైన సంకటనాశన గణేశ శక్తితో కలిసి ధ్యానం చేద్దాం. అందరూ స్థిర సుఖాసనం వేసుకుని కూర్చోండి ఫ్రెండ్స్. కళ్ళజోడుంటే తీసేయండి, చేతుల్లో చేతులు పెట్టుకోండి, కాళ్ళు క్రాస్ చేసుకోండి, కళ్ళు మూసుకోండి, శ్వాసని గమనిస్తూ ఉండండి. ముందుగా గణనాథుని యొక్క పాదములు దర్శించి నమస్కరించి ఆ గణనాథుని హృదయంలో స్థాపన చేయండి. ఇప్పుడు మీ గురువులకు మనస్ఫూర్తిగా భావస్థితిలో వారికి పాదాభివందనం చేయండి ఫ్రెండ్స్. నవశక్తులను ప్రసాదిస్తూ మన యొక్క జీవితాన్ని ముందుకు తీసుకువెళ్తున్న నవగ్రహాలకు ధన్యవాదాలు తెలియచేయండి. అష్టశక్తులను ప్రసాదించే అష్టదిక్పాలకులకి ధన్యవాదాలు తెలియచేయండి. నమస్కరించండి. పరిపూర్ణమైన భావస్థితిలో మీ భావతరంగములు గణేశుని యొక్క భావతరంగములతో ఏకం చేస్తూ శ్వాసని గమనిస్తూ మంత్రరాజం చేసే పని మంత్రరాజం చేస్తుంది, శ్వాస చేసే పని శ్వాస చేస్తుంది. మీరు ధ్యాన నిమగ్నులై కూర్చోండి ఫ్రెండ్స్. श्री गणेशाय नमः. प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुकामार्थसिद्धये. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो. विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्. जपेत् गणपति स्तोत्रं षडभिरमासे फलं लभेत्.
संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रं षडभिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे
आयुकामार्थसिद्ध्यये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रम् षडभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। దేవతలందరూ నిన్ను ధ్యానించి నీ శక్తిని పొంది సంకటముల నుండి బయటపడిరి. ఓ గణేశ, వంపుతొండము కలిగిన వాడవు, ఏకదంతము కలిగిన వాడవు, మధురమైన గోధుమ రంగు కన్నులు కలిగిన వాడవు, ఏనుగు ముఖము వంటి ముఖము కలిగిన వాడవు, పెద్ద పొట్టతో భారీ కాయముతో సర్వ సంకటాలను హరించువాడవు. నా జీవితంలోని సర్వ సంకటములను హరించుజేయునుగాక అని అందరూ సంకల్పాన్ని పెట్టుకోండి ఫ్రెండ్స్. పెట్టుకుని చక్కగా గణేశునితో కలిసి ధ్యానం చేద్దాం. శ్వాస మీదే ధ్యాస పెట్టండి. श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्ध्यये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं
गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रं षडभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो
पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रम् षडभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्ध्यये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रम् षडभिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।
श्रीगणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रं षडभिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम्
नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रम् षडभिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। స్వామి, ముదురు గచ్చకాయ రంగులో మెరిసేటి వాడవు, చంద్రుని శిరస్సుపై ధరించిన వాడవు, కోరికలు, భావాలు, ఆశలు, ఆశయాలు అనే విఘ్నాలను నాశనం చేయు నాయకుడవు, దేవగణములకు అధిపతివి, గజముఖము కలిగిన వాడవు. నీ శక్తితో ధ్యానము చేయడం వల్ల అందరి జీవితాలలో సకల సంకటములను నాశనం చేసి ధర్మార్థకామ మోక్షములు ప్రసాదించువాడవు. నిన్ను నేను మనస వాచ కర్మణ ధ్యానించుచున్నాను. ధర్మరాజు నీ శక్తితో ధ్యానము చేసి యుద్ధములో శత్రువులను సంహరించి రాజ్యమును పొందినాడు కదా. అహల్య తన జీవితంలోని సంకటాలను తొలగించుటకు నీ శక్తిని ఆశ్రయించి తన భర్త గౌతముని చేరుకుంది కదా. దమయంతి తన జీవితంలోని సర్వ సంకటములను తొలగించుకుని నలచక్రవర్తిని చేరుకుంది కదా. లంకలో సీతను వెతుకుటకు వెళ్ళిన ఆంజనేయుడు నిన్ను ధ్యానించగా సర్వ సంకటములను విఘ్నములను నాశనం చేసిన వాడివి కదా. ఓ సంకటహర శక్తి, అందరి జీవితాలలోని సంకటాలను తొలగిస్తూ ధర్మార్థకామ మోక్షములను ప్రసాదించునుగాక. సర్వవేళలా బుద్ధి సిద్ధి అనే శక్తులను ప్రసాదించి మా యందు కృపను చూపించుగాక. श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथम
प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रम् षडभिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्
च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां, धनार्थी लभते धनम्, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रम् षडभिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम्, नवमं भालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननम्, द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां, धनार्थी लभते धनम्, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रम् षडभिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च
लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। లాస్ట్ 1 minute అద్భుతమైన ధ్యానం చేస్తూ ఉన్నాం. ఎవ్వరూ కళ్ళు తెరవద్దు. అనంతమైన శక్తి స్వరూపంగా విరాజిల్లుతున్న గణనాథుని యొక్క శక్తితో ఏకమై ఈ ధ్యానాన్ని చేస్తున్నాం ఫ్రెండ్స్. మరొక్కసారి మీ సంకల్పాన్ని స్వామికి విన్నవించుకోండి. లాస్ట్ 30 seconds. నెమ్మదిగా చేతులు విడదీస్తూ రబ్ చేస్తూ కళ్ళ మీద పెట్టుకోండి ఫ్రెండ్స్. 5 4 3 2 1 0. నెమ్మదిగా చేతులు తొలగిస్తూ ఈ అద్భుతమైన ధ్యానానికి ఒక్కసారి ధన్యవాదాలు తెలియజేద్దాం. అలాగే గణనాథునికి, వారి యొక్క పరివారానికి, సకల దేవతా స్వరూపమై విరాజిల్లుతున్న గణేశునికి ఒక్కసారి ధన్యవాదాలు తెలియజేద్దాం. అలాగే మన్ని ఇటువంటి మార్గంలో నడిపిస్తున్న మన గురువులందరికీ కూడా ధన్యవాదాలు తెలియజేద్దాం. హరే కృష్ణ, కృష్ణార్పణం.